कदापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां बलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। इदानीं रसगंगाधरे अभिनव गुप्त सम्मतेन रसस्वरूपेण सम्बद्धः यः ग्रन्थः स व्याख्यायते। तत्र पूर्वं व्याख्यातम् इदं वाक्यं वर्णनित्यतायामिव व्यञ्जकताल्वादि व्यापारस्य गकारादौ विभावादि चर्वणावधित्वात् आवरणभङ्गस्य निवृत्तायां तस्यां प्रकाशस्य आवृतत्वात् विद्यमानोऽपि स्थायी न प्रकाशते इति यावत् गतदिने विचारः जातः। अद्य यद्वा विभावादि चर्वणा महिम्ना इत्यारभ्य विचार्यते। पूर्वं प्रतिपादितं यत् रसास्वादक्रमे विभावादीनां प्रत्येकं पृथक् पृथक् चर्वणा भवति। विभावः पृथक् रूपेण प्रतीयते, अनुभावः अपि तथैव, व्यभिचारी अपि तथैव पृथक् रूपेण ज्ञायते। एवं विभावादीनां पूर्वं पृथक् रूपेण चर्वणा भवति, तत्पश्चात् सम्मिलितानां विभावादीनां अपरा चर्वणा भवति। तया एव द्वितीयया चर्वणया आवरणभङ्गः भवति इति पूर्वं प्रतिपादितम्। किन्तु यद्वा इति ग्रन्थेन प्रतिपाद्यते यत् आनन्दाकारा या चित्तवृत्तिः भवति तां चित्तवृत्तिं विना आवरणभङ्गः न संभवति। अतः आवरणभङ्गस्य कारणम् आनन्दाकारा चित्तवृत्तिः एव स्वीकरणीया, न तु विभावादीनां समुदितानां चर्वणा। पूर्वं प्रतिपादितं यत् समुदितानां विभावादीनां चर्वणया चिद्गतम् आवरणं भज्यते। किन्तु अत्र प्रतिपाद्यते यत् आनन्दाकारा वृत्तिः यावत् न उदेति तावत् आवरणभङ्गः न संभवति। पूर्वमते विभावादि समुदित चर्वणायाम् आवरणभङ्गजनकत्वं यत् कल्पितं वर्तते तद् अपूर्वम् अस्ति। किन्तु आनन्दाकारचित्तवृत्तौ आवरणभङ्गकारणत्वं वास्तवं वर्तते। अतः आनन्दाकारा चित्तवृत्तिः एव आवरणभङ्गस्य कारणत्वेन स्वीकरणीया। सा चित्तवृत्तिः विभावादि चर्वणा महिम्ना जायते। तो विभावादि चर्वणा महिम्ना तत्तत् स्थायुपहित स्वरूपानंदाकारा तैः तैः स्थायिभिः एवं तैः तैः विभावादिभिः तत्तत् शब्देन विभावादयः अपि अत्र ग्राह्याः। अतः विभावादिभिः संबलितः यः वर्तते स्थायी भावः तेन उपहितः प्रमातुः स्वरूपभूतं
स्वरूपभूतः यः आनन्दः तदाकारा चित्तवृत्तिः उदेति यथा योगिनः सविकल्पक समाधौ चित्तवृत्तिः उदेति। समाधिपदेन अत्र सविकल्पकः एव समाधिग्राह्यः। यतो हि विभावादि चर्वणा महिम्ना या चित्तवृत्तिः उच्यते जन्यते सा सविकल्पा एव भवति। तत्र हि विभावादीनां परामर्शः भवति। इत्थं तैः तैः विभावादिभिः स्थायिभिश्च उपहितं यत् स्वरूपं वर्तते आनन्दः उपहितः यः स्वरूपभूतः आनन्दः तदाकारा चित्तवृत्तिः अहम् आनन्दः इत्याकारा या चित्तवृत्तिः वर्तते तया चित्तवृत्त्या आवरणभङ्गः भवति। तदनन्तरं चिता भग्नावरणया चिता विभावादि संबलितः अंतःकरणगतः स्थायी भावः प्रकाश्यते। यः स्थायी भावः रसः उक्तः। ऐसा एव तैः तैः विभावादिभिः स्थायिभिश्च उपहिता स्वरूपभूतानन्दाकारा या चित्तवृत्तिः वर्तते सा एव तन्मयी भवन शब्देनापि निगद्यते। अतएव अग्रे उक्तं तन्मयी भवनम् इति यावत् विभावादीनां यदा चर्वणा आस्वादः भवति तदनन्तरं विभावादि विशिष्टः यः स्थायी भावः तेन उपहितः यः वर्तते प्रमातुः स्वरूपभूतः आनन्दः तदानन्दाकारा चित्तवृत्तिः तन्मयता उच्यते। तन्मयी भवनम् अपि कथ्यते। अनया एव चित्तवृत्त्या आवरणभङ्गः भवति इति यद्वा इति चित्तवृत्ति उपजायते इति यावत् विद्यमानस्य ग्रन्थस्य अभिप्रायः अस्ति। यद्वा इतः पूर्वम् उक्तम् आसीत् यत् विभावादीनां प्रत्येकं पृथक् पृथक् चर्वणा भवति। तदनन्तरं समुदितानां विभावादीनां चर्वणा भवति। तो समुदित विभावादि चर्वणया आवरणभङ्गः भवति। किन्तु अत्र समुदित विभावादि चर्वणायाम् आवरणभङ्गजनकत्वम् अपूर्वत्वेन कल्पनीयं भवति। किन्तु आनन्दाकारायां चित्तवृत्तौ आवरणभङ्गजनकत्वम् अपूर्वत्वेन कल्पनीयं न भवति। नवीनत्वेन स्वीकरणीयं न भवति। एवं एतादृश्या चित्तवृत्त्या आवरणभङ्गः भवति। इत्थम् आवरणभङ्गः केन भवति इति प्रश्नस्य उत्तरद्वयं पण्डितराजेन दत्तं। तत्र प्रथमम् उत्तरम् अस्ति समुदित विभावादि चर्वणया आवरणभङ्गः भवति। किन्तु तत्र आवरणभङ्गजनकतायाः अपूर्वत्वं कल्पनीयं भवति कि समुदित विभावादि चर्वणायाम् आवरणभङ्गस्य जनकता अस्ति। अतः द्वितीयम् उत्तरं दत्तं यत् आनन्दाकार चित्तवृत्तौ आवरणभङ्गजनकत्वं वस्तुतः अपूर्वं नास्ति, अपूर्वत्वेन कल्पनीयं न भवति, अपितु स्वतः तत्र आवरणभङ्गजनकत्वं सिद्धम् अस्ति। तो आनन्दाकारा एतादृशी या वर्तते चित्तवृत्तिः
तया एव आवरणस्य भंगः इति द्वितीयम् उत्तरम् अस्ति। तन्मयी भवनम् इति यावत् एषा चित्तवृत्ति तन्मयी भाव शब्देनापि निगद्यते। अत्र आनन्दस्य उल्लेखः अस्ति। पूर्वमपि प्रतिपादितं यत् आनन्देन सह गोचरीक्रियमाणः रत्यादिः रसः उच्यते। अत्रापि आनन्दाकारचित्तवृत्तेः आवरणभङ्गतायाः प्रतिपादने आनन्दस्य उल्लेखः अस्ति। तर्हि प्रश्नः भवति, अत्र कः आनन्दः ग्राह्यः? किं लौकिकः यः आनन्दः वर्तते, लौकिकं यत् सुखान्तरं वर्तते, तद्वत् अस्ति अयम् आनन्दः अथवा तद्भिन्नः? तर्हि उच्यते आनन्दो हि अयं न लौकिक सुखांतर साधारणः। लौकिकी सुखाकारा या चित्तवृत्तिः भवति, अहं सुखी इति। अतः लौकिकं यत् सुखांतरं वर्तते, अन्यत् सुखं वर्तते, यत् साधारणं भवति, सर्वेषु भवति, सहृदये असहृदये च भवति, असहृदयोऽपि कदाचित् अनुभवति अहं सुखी इति। तो लौकिकं यत् सुखं वर्तते, यत् सहृदया सहृदय साधारणं भवति, तत् सुखम् अत्र आनंद शब्देन विवक्षितं नास्ति। यतो हि लौकिकं सुखम् अंतःकरण वृत्तिरूपं भवति। अहं सुखी इति सुखाकाराया अंतःकरण वृत्तिः वर्तते, तद्रूपम् एव लौकिकं सुखं भवति। अयम् आनन्दः यः अस्ति स तु प्रमातुः स्वरूपभूतः वर्तते, स अंतःकरण वृत्तिरूपः नास्ति। तदेव उच्यते आनन्दो हि अयं न लौकिक सुखांतर साधारणः अनन्तःकरण वृत्तित्वात्। लौकिकं यत् सुखांतरं भवति, तत् सुखांतरम् अंतःकरण वृत्तिरूपं भवति। इदं तु अनन्तःकरण वृत्तिरूपम् अस्ति। यतो हि आत्मनः प्रमातुः स्वरूपं वर्तते अयम् आनन्दः। आत्मनः हि आनन्दरूपता सच्चिदानन्द इत्यादौ प्रतिपादितम् अस्ति, आत्मनः आनन्दरूपता। अतः विभावादि चर्वणा महिम्ना या तत्तत् स्थाय्युपहित स्वरूपानंदाकाराया चित्तवृत्तिः भवति, तत्र यः आनन्दः अस्ति। अथवा पूर्वं यदुक्तम् आनन्देन सह गोचरी क्रियमाणः रत्यादिः, तत्रापि आनन्द शब्देन स्वरूपभूतः आनन्दः यत्र गृहीतः अस्ति, अयम् अंतःकरण वृत्तिरूपः आनन्दः नास्ति। तो अनन्तःकरण वृत्तिरूपत्वात् अयम् आनन्दः न लौकिक सुखांतर साधारणः। इत्थम् अभिनव गुप्त मम्मटादि मतम् आश्रित्य रसस्वरूपं विचारितम्। अतः निष्कर्ष रूपेण अग्रे कथयति अभिनव गुप्त मम्मटादीनां मते भग्नावरण चिद विशिष्टः रत्यादिः यः स्थायी भावः
स एव रस शब्देन उच्यते। अग्रे वाक्यम् अस्ति इत्थम् अनेन प्रकारेण अभिनवगुप्त मम्मट भट्टादि ग्रंथस्वारस्येन अभिनवगुप्तस्य यः अभिनवगुप्तः ध्वन्यालोकस्य लोचनं नाट्यशास्त्रस्य अभिनवभारतीं च साहित्यशास्त्रे लिलेख। तस्य अभिनवगुप्तस्य यः ग्रन्थः वर्तते अभिनवभारती ध्वन्यालोकलोचनम् एवं मम्मट भट्टस्य यः ग्रन्थः वर्तते काव्यप्रकाशः एवं आदिपदेन अभिनवगुप्तानुयायिनः ये अन्ये आलंकारिकाः सन्ति तेषां ग्रन्थानां स्वारस्येन सिद्धं भवति। तेषां ग्रन्थानाम् अभिप्रायः वर्तते कि भग्नावरण चिद विशिष्टः रत्यादिः स्थायी भावः रसः अस्ति इति स्थितं भवति। तो स्थायी भावः चिद विशिष्टः स्थायी भावः रसः इति अभिनवगुप्तादीनां मतं वर्तते। किन्तु पंडितराजः अत्र कथयति यत् श्रुतौ रसशब्दस्य प्रयोगः चिति वर्तते। रसशब्दस्य अर्थः चैतन्यं वर्तते। चैतन्ये रसशब्दः प्रयुक्तः। अग्रे स्वयमेव ग्रन्थकारः तां श्रुतिं तच्छ्रुतिवाक्यम् उद्धरिष्यति यदस्ति रसो वै सः। तो सः यः वर्तते परमात्मा आत्मा स रसः अस्ति। अतः चित् या वर्तते चैतन्यम् आत्मा स एव रसशब्देन अभिहितः। तो वेदांत प्रसिद्धः रसशब्दवाच्यः चित् रूपः अर्थः वर्तते। चैतन्यम् अस्ति तो रसशब्दः संकेतितः तत्र वर्तते चैतन्ये। एवं साहित्यशास्त्रेऽपि रसशब्देन मुख्य रूपेण चैतन्यमेव वाच्यत्वेन स्वीकरणीयम्। कि रसशब्दस्य अर्थः वर्तते चैतन्यम्। किन्तु वेदांत प्रसिद्ध रसशब्दवाच्यं चैतन्यं वर्तते तत् निरवच्छिन्नं चैतन्यम् अस्ति। शुद्धं चैतन्यं वर्तते। शुद्धा चित् वर्तते। किन्तु अत्र विभावादि संबलित स्थायी भावेन उपहिता या वर्तते चित् सा चितरस शब्देन स्वीकरणीया विवक्षणीया। तो रस शब्दस्य चित् परत्वं चिद्बोधकत्वं रसो वै सः इति श्रुतिवाक्येन स्वीकृतम्। अतः आलंकारिकैः अपि चित् एव रसपदेन स्वीकरणीया। किन्तु सा चित् स्थायी भावेन उपहिता वर्तते। तदेव उच्यते वस्तुतस्तु वक्ष्यमान श्रुति स्वारस्येन वक्ष्यमाना या श्रुतिः वर्तते रसो वै सः इति श्रुतिः उपनिषद्वाक्यं यदस्ति तस्य स्वारस्येन तस्य अभिप्रायेण रत्याद्यवच्छिन्ना भग्नावरणा चिदेव रसः। वेदान्तस्य रसः निरवच्छिन्ना चित् वर्तते। अत्र साहित्यशास्त्रस्य रसः रत्याद्यवच्छिन्ना भग्नावरणा चित् अस्ति।
वेदांतगतापि चित् भग्नावरणा एव वर्तते। अतः भग्नावरणत्वं तु उभयत्र समानम् अस्ति, किन्तु रत्याद्यवच्छिन्नत्वं काव्य प्रतिपाद्ये रस पदबोध्ये चैतन्ये भवति। तो रत्याद्यवच्छिन्ना भग्नावरणा चिदेव रसः इव कारेण यत्र भग्नावरण चिद विशिष्ट रत्यादेः रसपदबोध्यत्वं निषिध्यते व्यवच्छिद्यते। अत्र विशेष्य भावस्य व्यत्यासः अस्ति, वैपरीत्यं वर्तते। मम्मटादि मते भग्नावरणाचित् विशेषणत्वेन निवेशिता अस्ति, तत्र विशेष्यत्वेन रत्यादीनां निवेशः वर्तते। अतएव उच्यते भग्नावरणाचिद् विशिष्टः रत्यादि। तो भग्नावरणाचित् रत्यादौ विशेषणं भवति। तो रत्यादेः तत्र विशेष्यता। अभिनवगुप्तादि मते रत्यादेः विशेष्यता अस्ति, भग्नावरणायाः चितः विशेषणता वर्तते। भग्नावरणाचित् विशेषणं भवति एवं रत्यादिः विशेष्यं भवति। किन्तु पंडितराजः कथयति नहीं, चिद एव विशेषणत्वेन निवेशनीया। तर्हि रत्याद्यवच्छिन्ना अर्थात रत्यादि विशिष्टा भग्नावरणा चिदेव रसपदेन बोद्धव्या। अत्र रसो वैसः इति श्रुतेः स्वारस्यं वर्तते। श्रुतिः चितमेव चैतन्यमेव रसपदेन सूचयति। अत्र रत्यादेः विशेषणत्वं भवति, चितश्च विशेष्यता भवति। इत्थम् अत्र अभिनवगुप्तादि मते भग्नावरण चिन्निष्ठ प्रकारता निरूपित विशेष्यतावान् रत्यादि भवति। पंडितराज मते तु रत्यादि निष्ठ प्रकारता निरूपित विशेष्यतावती चिदेव भवति। चित् विशेष्यत्वेन निवेशिता वर्तते। इत्थम् अभिनवगुप्तादि मतं भवतु अथवा पंडितराजेन उक्तं मतं भवतु, काव्यशास्त्रीयः रसपदार्थः अखण्डः न सिद्ध्यति, अपितु सखण्डः वर्तते। यतो हि तत्र द्वौ खण्डौ भवतः रत्यादि स्थायी भावः एवं भग्नावरणा चित्। अनयोः विशेष्य विशेषण भावे एव अत्र वैमत्यं प्रतिपादितम्। उभय मते विशिष्टः पदार्थः अस्ति रसः। काव्यशास्त्रीयः रसः विशिष्टः पदार्थः। रत्यादि विशिष्टात् चिद् भवतु अथवा चिद् विशिष्टः रत्यादि भवतु। न केवलः रत्यादिः रसपदेन उच्यते काव्यशास्त्रे, नापि केवला चिदेव रसपदेन स्वीकरणीया। केवला चित्तु वेदान्ते एव रसपदेन स्वीक्रियते। अतः विशिष्टः अस्ति रसपदार्थः। अत्र विशिष्टे रसपदार्थे चिद् रूपः एकः अंशः, रत्यादि रूपः एकः अंशः। तत्र चिद् रूपः यः अंशः वर्तते स नित्यः वर्तते। चित् चैतन्यं हि नित्यं भवति। एवं च
चित् या वर्तते सा स्वप्रकाशा भवति, स्वप्रकाशत्वं तत्र भवति। चित् चैतन्यम् आत्मानम् अपि प्रकाशयति, अन्यतरत्यादि अपि प्रकाशयति। रस पदार्थस्य चित् रूपः यः अंशः वर्तते तत्र नित्यत्वं वर्तते, स्वप्रकाशत्वं च वर्तते। एवं चिद्गतं चिदंशगतं नित्यत्वम् आदाय व्यवहारः भवति नित्यः रसः। एवं चिदंशम् आश्रित्य व्यवहारः भवति रसः, स्वप्रकाशः वर्तते। एवं विशिष्टे रस पदार्थे चिदंशमादाय नित्यत्वस्य स्वप्रकाशत्वस्य च सिद्धि भवति। चित् ही स्वयं प्रकाश्या भवति। चितः प्रकाशनाय प्रकाशान्तरस्य अपेक्षा न भवति। यथा लौकिक व्यवहारे घटादि प्रकाशनाय सूर्यस्य आवश्यकता भवति, किंतु सूर्यस्य स्वरूप प्रकाशनाय अन्यस्य प्रकाशस्य आवश्यकता न भवति। तर्हि रसः चिदंशम् आदाय स्वप्रकाशः नित्यश्च व्यवह्रियते। अत्र चिदंशः मम्मटादि मते विशेषणं भवति। एवं रसो वैसः इति श्रुतिस्वारस्येन पंडितराज मते चित् पदार्थः विशेष्यः भवति, विशेष्यं भवति। तदेव उच्यते सर्वथा एव सर्वैः प्रकारैः। अभिनव गुप्तादि मतं भवतु अथवा पंडितराजस्य मतं भवतु, सर्वथा अस्याः विशिष्टात्मनः नित्यत्वं स्वप्रकाशत्वं च सिद्धम्। मम्मटादि मते चिद् विशिष्टः रत्यादिः रसः उच्यते, यतः चित् विशेषणं वर्तते। और पंडितराज मते तु चित् विशेष्य भूता, यतेव उक्तं विशिष्टात्मनः अस्य विशेषणं विशेष्यं वा चिदंशम् आदाय नित्यत्वं स्वप्रकाशत्वं च सिद्धं भवति। एवं यदि रत्यादि रूपम अंशं गृह्णीमः तदा रत्याद्यंशः अभिनव गुप्तादि मते विशेष्य भूतः अस्ति। पंडितराज जगन्नाथ मते तु रत्याद्यंशः विशेषण भूतः वर्तते। अतः विशेषणं विशेष्यं वा रत्याद्यंशम् आदाय रसस्य अनित्यत्वं सिद्ध्यति। रत्यादयः हि अनित्याः सन्ति, तेषाम् आत्मसत्साक्षात्कारे सति वासनाभूतानामपि तेषां रत्यादीनां विनाशः स्वीक्रियते। रत्यादयः अनित्याः सन्ति। एवं रत्यादिः जड़ पदार्थः यः वर्तते अंतःकरणस्य धर्मः स चिता एव प्रकाश्यते। अतः रत्याद्यंशे इतर भाष्यत्वं वर्तते। इतरया चिता प्रकाश्यमानत्वम् अस्ति। पूर्वम् उक्तम् अंतःकरणस्य धर्माः एते रत्यादयः भग्ना वर्णया चिता एव प्रकाश्यन्ते। अतः रत्यादिषु इतर भाष्यत्वं पर प्रकाश्यत्वम् अस्ति, स्वप्रकाशत्वं नास्ति। यथा घटः पर प्रकाश्यः भवति, प्रदीपादि प्रकाशेन स प्रकाश्यते, अतः स इतर भाष्यः इतरेण प्रकाशनीयः अस्ति। किंतु प्रदीपादिः सूर्यः वा स्वप्रकाशः वर्तते, इतर भाष्यः स नास्ति। इत्थं रत्यादौ अनित्यत्वम् अस्ति,
इतर भाष्यत्वम् अस्ति। अतः रत्याद्यंशम् आदाय व्यवहारः भवति यत् रसः अनित्यः वर्तते, रसः इतर भाष्यः वर्तते। इत्थं काव्यशास्त्रीयः यः वर्तते रसपदार्थः स अंशभेदेन नित्योपि वक्तुं शक्यते, स्वप्रकाशोपि वक्तुं शक्यते, एवं च अनित्योपि वक्तुं शक्यते, इतर भाष्योपि वक्तुं शक्यते। तदेव उक्तं रत्याद्यंशम् आदाय तु अनित्यत्वम् इतर भाष्यत्वं च अस्ति। अग्रे उच्यते चर्वणा पदार्थः कः वर्तते। विभावादि चर्वणा इति उक्तम्। पुनः समुदित विभावादीनां चर्वणा इति उक्तम्। तर्हि चर्वणा का, तर्हि उच्यते चर्वणा च अस्य चिद्गता वर्णभङ्गः एव। चिद्गतं यत् आवरणं वर्तते, चितः आनन्दरूपः यः अंशः, तस्य आवरकं यत् अज्ञानं वर्तते, तस्य भङ्गः यः वर्तते, सा एव चर्वणा अस्ति। तो चिद्गता वर्णभङ्गः चर्वणा उच्यते। चर्वणा आस्वादः, पुनः पुनः भावना इत्यपि उच्यते। किन्तु अत्र वदति चर्वणा पदेन चिद्गता वर्णभङ्गः स्वीकरणीयः। अथवा मतान्तरेण यत्र समुदित विभावादि चर्वणा न स्वीक्रियते, यद्वा इति पंक्त्या यत् मतं प्रतिपादितं तत्र उक्तं तत्तत्स्थाय्युपहिता तत्तत्स्थाय्युपहित स्वरूपानंदाकारा चित्तवृत्तिः। तो सा जा चित्तवृत्तिः वर्तते, सा एव चर्वणा उच्यते। तो चर्वणा चास्य चिद्गता वर्णभङ्गः एव प्रागुक्ता तदाकारान्तःकरण वृत्तिः वा। तदाकाराः अत्र तत्पदेन तत्तद् विभावादि तत्तत्स्थायी भावोपहितः यः वर्तते स्वरूपम् आनन्दः, स्वरूपभूतः आनन्दः स गृह्यते। तत्तादृशानन्दाकारा अंतःकरणस्य वृत्तिः, चित्तस्य वृत्तिः या वर्तते, सा एव चर्वणा। तर्हि चर्वणा पदार्थः कः? तर्हि वक्तुं शक्यते आवरणभङ्गः यदि समुदित चर्वणा पक्षः स्वीक्रियते तत्पक्षे, अथवा तादृशी अंतःकरणवृत्तिः यस्यां वृत्तौ आनन्दः प्रकाशितः भवति, आनन्दः प्रतिबिम्बितः भवति, यह आनन्दः स्वरूपभूतः वर्तते और यत्र स्थायी भावस्य उपधानं भवति। स्थायी भाव विशिष्टः आनन्दः और स्थायी भावोपि विभावादि विशिष्टः। एवं विभावादिभिः विशिष्टः यः स्थायी भावः, तेन विशिष्टः स्वरूपभूतः यः आनन्दः, तदानन्दाकारा अंतःकरणस्य वृत्तिः चर्वणा अथवा अस्ति। इत्थं चर्वणा पदार्थः अत्र पंडितराजेन प्रतिपादितः। पुनः अग्रिमः ग्रन्थः यः वर्तते तद्विषये पुनः स्वः प्रतिपादयिष्यते। मन्ये स्वः अभिनवगुप्तादि सम्मतं यत् रसस्वरूपं तेन सम्बद्धस्य ग्रन्थस्य विचारः पूर्णताम् एष्यति। अस्तु, अद्य एतावदेव।